ब्रह्म सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः त्वं ईश्वरो गुणातीतो ज्योतिरूपः सनातनः प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः नानारूपविधाता त्वं भक्तानां ध्यानहेतवे येषु रूपेषु यत्प्रीति तद्रूपं बिभर्षि च सूर्यस्तं सृष्टिजनक आधारः सर्वतेजसां सोमस्तं शशिपाता च सततं शीतरश्मिना वायुस्तं वरुणस्तं च त्वं अग्निः सर्वदाहकः इन्द्रस्तं देवराजश्च कालो मृत्युर्यमस्तथा मृत्युञ्जयो मृत्युः कालकालो यमान्तकः वेदस्तं वेदकर्ता च वेदाङ्गपारगः विदुषां जनकस्तं च विद्वांश्च विदुषां गुरुः मन्त्रस्तं हि जपस्तं हि तपस्तं तत्फलप्रदः वाक्त्वं वागदिदेवी त्वं तत्कर्ता तद्गुरुः स्वयम् अहो सरस्वती बीजं कस्त्वं स्तोतुमिहेश्वरः मुक्तशैलेन्द्र स्तस्थो धृत्वा पदाम्बुजं तत्र वासतमाबोध्य चावरुह्य वृषाच्छिवः स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे अपुत्रो लभते पुत्रं मासमेकं पठेद्यदि भार्याहीनो लभेत् भार्यां सुशीलां सुमनोहरां चिरकालगतं वस्तु लभते सहसा ध्रुवं राज्यभ्रष्टो लभेत् राज्यं शङ्करस्य प्रसादतः श्मशाने च शत्रुग्रस्ते अतिसङ्कटे गभीरे अतिजलाकीर्णे भग्नपोते विषादने रणमध्ये महाभीते हिंस्रजन्तु समन्विते सर्वतो मुच्यते स्तुते